प्रधाय नमः, विश्वरूपा प्रदर्शकाय नमः, सत्यभाषिणे नमः, सत्यगर्भाय नमः, सत्यभारताय नमः, जयिने नमः, सुभद्रपूर्वजाय नमः, विष्णवे नमः, भीष्मामुक्तप्रदायकाय नमः, जगद्गुरुवे नमः, जगन्नाथाय नमः, वेणुनाथ विशारदाय नमः, प्रशाम्भूधर विध्वांसिने नमः, नानासुर हरान्तकाय नमः, ॐ युधिष्ठिर प्रतिष्ठिते नमः, परिधीपरः वसन्तकाय नमः, पार्थसारथाय नमः, अव्यक्ताय नमः, गीतामृत महोदाताय नमः, कालिया मणिमाणिक्यारञ्जिता श्रीपादाम्बुजाय नमः, दामोदराय नमः, युद्धभोक्ते नमः, दानवेन्द्रविनाशकाय नमः, नारायणाय नमः, ब्रह्मणे नमः। ॐ पन्नगशय पन्नगाशनवाहनाय नमः, जलक्रीडसमायुक्त गोपवस्त्र हरायकाय नमः, पुण्यश्लोकाय नमः, तीर्थपादाय नमः, वेदवेद्याय नमः, धयनिधाय नमः, सर्वतीर्थात्मकाय नमः, सर्वग्रहरूपिणे नमः, वरात्पराय नमः, श्रीकृष्णाय नमो नमः। अष्टोत्तरशतनामावलिपूजा समर्पयामि। ॐ श्री साईनाथाय नमः, लक्ष्मीनारायण कृष्णाय माताय नमः, गोदावरी नमः, भूतवासाय नमः, भूतवैश्वभोजिताय नमः, कालाकाय नमः, कालात्पुराय नमः, वर्धाय नमः, मत्तमय नमः, जीवाय नमः, मायाय नमः, सर्वाधाय नमः, अन्नवसुधाय नमः, आरोग्याय नमः, रामधर्मङ्गलिप्राय नमः, बुद्धिप्राय नमः, पुत्रमित्रकलात्मन्याय नमः, योगस्य नमः, बन्धाय नमः, माधवाय नमः, सत्यात्मकाय नमः, प्रियाय नमः, बुद्धाय नमः, त्रयाय नमः, सत्यात्म्याय नमः, नित्यानन्दाय नमः, परशुराय नमः, प्रणेशिवाय नमः, परब्रह्मणे नमः, परमात्मने नमः, ज्ञानसम्पन्ने नमः, जगदापितरमे नमः, भक्तानां भक्तानां भक्तवराधीन भक्तानुदायन भक्तपितराय नमः, प्रेमधाय नमः, सिद्ध्याय लोकदेवात्मः अष्टाक्षराय नमः, उदयवन्द्वेधाय नमः, परमध्वंसाय नमः, सिद्धार्थगताय नमः, गुणातीतगुणात्मकाय नमः, अन्तर्गताय नमः, अमितप्रियाय नमः, दुःखजोभ्याय नमः, पुरातिजाय नमः, त्रिलोकेशमिताय नमः, शकटधर्मधर्मविभूताय नमः, स्वरूपसुन्दाय नमः, त्रिलोचनाय नमः, रूपपञ्चमूर्त्याय नमः, रूपत्ताय नमः, त्रिशाय नमः, त्रिमुख्याय नमः, त्रिगुणाय नमः, असहाय साय नमः, अनाथाय नमः, जीवाय नमः, सर्वाभावाय नमः, अकर्मणे गुरुस्वरूपेण नमः, श्रवणतीर्थाय नमः, तीर्थाय नमः, वासुदेवाय नमः, सुन्दराय सत्याय नमः, लोकाय नमः, भवताय नमः, मिताय नमः, भास्करपराय नमः, ब्रह्मचर्यपुत्राय नमः, विद्याय नमः, सत्यधर्मपराय नमः, विद्याय नमः, योगिनपदाय नमः, दत्ताय नमः, कृष्णाय नमः, नमः, अत्यन्तमङ्गलाय नमः, कामादिप्रदक्षिणाय नमः, वेदान्तानुवाप्राय नमः, सर्वप्रथमदाय नमः, श्रीदक्षिणामूर्तये नमः, वेङ्कटेश्वराय नमः, मुकुन्दाध्याय नमः, संसारः सर्वदुःखाक्षयकराय नमः, त्रिपुरेश्वरसोमुखाय नमः, रामकृताय नमः, ब्रह्मकराय नमः, परमाविश्वराय नमः, समरधर्मस्थापनाय नमः, श्री सच्चिदानन्द सद्गुरु साईनाथाय नमो नमः। अष्टोत्तर शतनामावलिपूजां च समर्पयामि। आयने तु परायणे पुष्पैः समर्पयामि। धूपं वनस्पत्यर्भवेद्यं नानालङ्कारभूषिताम् आग्रेयां सर्वदेवां धूपं गोपमाघ्रापयामि। धूपदीपानन्तरं नैवेद्यम्। ॐ भूर्भुवः। समर्पयामि। नमो वजम्बैः श्रवणाय परमे समे कामां कामकामाय मह्यं कामेश्वरो वै श्रवणाय। कुबेराय वैश्रवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यं भोग्यं अराज्यमिरा।